सर्वेभ्यो नमो नमः। आज मैं लघुसिद्धांत कौमुदी का स्वार्थिका और स्त्री प्रत्यय सुनाने जा रहा हूँ। श्री गणेशाय नमः। अथ स्वार्थिकाः इवे प्रतिकृतौ कन् स्यात् अश्व इव प्रतिकृतिरश्वकः। सर्वप्रातिपदिकेभ्यः स्वार्थे कन् अश्वकः तत् प्रकृतवचने मया प्राचुर्येण प्रस्तुतं प्रकृतं तस्य वचनं प्रतिपादनं भावे अधिकरणे वा ल्युट् आद्ये प्रकृतिमन्नमन्नमयम् अपूपमयं द्वितीये तु अन्नमयो भक्षा अपूपमयं पर्व प्रज्ञादिभ्यश्च अडस्यात् प्रज्ञ एव प्राज्ञः प्राज्ञी स्त्री दैवतः बान्धवः बहवल्पार्थाचस्कारकादन्यतरस्याम् बहूनि ददाति बहुशः अल्पशः आद्यादिभ्यस्तस्यैरुपसंख्यानम् आदौ आदितः मध्यतः अन्ततः पृष्ठतः पार्श्वतः आकृतिगणोऽयं स्वेरण स्वरतः वर्णतः कृभ्वस्तयोगे चिर सम्पद्यकर्तरिच्युः अभूत तद्भाव इति वक्तव्यं विकारात्मतां प्राप्नुवत्यां प्रकृतौ वर्तमानाद् विकारशब्दात् स्वार्थे चुर्वा स्यात् कृभ्वस्तिभिर्योगे अस्य च्वौ अवर्णस्य ईत् स्यात् च्वौ वेर्लोपे च्वन्तत्वादव्ययत्वम् अकृष्णः कृष्णः सम्पद्यते तं करोति कृष्णे करोति ब्रह्मी भवति गंगी स्यात् अव्ययस्य च्वावित्वं नेति वाच्यं दोषाभूतमः दिवा भूता रात्रिः विभाषा सातिकार्ष्णे च्वी विषये सातिर्वा स्यात् कार्ष्णे सात् पदाद्योः सत्सत्वं न स्यात् कृष्णं शास्त्रमग्निः सम्पद्यते साग्नि दधिषिञ्चति चौ परे पूर्वस्य दीर्घः स्यात् अग्निः भवति अव्यक्तानुकरणात् द्वयजवरार्धादन्तौ डाच् द्वेजावावरं न्यूनं न तु ततो न्यूनम् एकाजिति यावत् तादृशमर्धं यस्य तस्मात् डाच् स्यात् कृभ्वस्तिभिर्योगे डाचि विवक्षिते द्वे बहुलम् इति डाचि विवक्षिते द्वित्वं नित्यमाम्रेडिते डाचीति वक्तव्यं डाच् परं यदा म्रेडितं तस्मिन् परे पूर्वपरयोर्वर्णयोः पररूपं स्यात् इति पकारयकारयोः पकारः अव्यक्तानुकरणात् किम् ईषत् करोति द्वयजवरार्धात् किं स्रत् करोति अवरेत् किं खरट् खरटा करोति अन्यतौ किं पठिति करोति इति स्वार्थिकाः इति तद्धिताः। अथ स्त्रीप्रत्ययाः स्त्रियाम् अधिकारोऽयं समर्थानामिति यावत् अजादितष्टाप् अजादीनामकारान्तस्य च वाच्यं यत् स्त्रीत्वं तत्र द्योत्ये टाप् स्यात् अजा एडिका अश्वा चटका मूषिका बाला वत्सा होडा मन्दा विलाता इत्यादि गंगा मेधा गंगा सर्वा उगितश्च उगिदन्तात् प्रातिपदिकात् स्त्रियां गीप् स्यात् भवति भवन्ति पचन्ति दिव्यन्ति टिट् धाडै द्वयसद्दघ्नै मात्रस्तय ठक् ठै कै परपः अनुपसर्जनं यट्टिदादितदन्तं यददन्तं प्रातिपदिकं ततः स्त्रियां गीप् स्यात् कुरुचरी नदट् नदी देवेट् देवी सौपर्णेयी ऐन्द्री औत्सी ऊरुद्वयसी ऊर्दध्नी ऊरुमात्री पंचतई आक्षिकी लावडिकी यादृशी इत्वरी नैस्नैकक्षुस्तरुतरुणानामुपसंख्यानं स्त्रैडी पौंसनी साक्तिकी याष्टिकी आढ्यंकरडी तरुडी तलुनी ययन्तात् स्त्रियां गीप् स्यात् अकारलोपे कृते हरस्तद्धितस्य हलः परस्य तद्धितयकारस्योपधाभूतस्य लोप इति परे गार्गी प्राचां स्फा तद्धितः ययन्तात् स्फो वा स्यात् सा च तद्धितः सिद्धगौरादिभ्यश्च सिद्भ्यो गौरादिभ्यश्च स्त्रियां गी स्यात् गार्ग्यायडी नर्तकी गौरी अनडुहि अनडवाहि आकृतिगणोऽयं वैश्य प्रथमवयो वाचिनो दन्तात् स्त्रियां गीप् स्यात् कुमारी द्विगोः
द्विगोः अदन्तात् द्विगोर्गीप् स्यात् त्रिलोकी अजादित्वात् त्रिफला त्रैनीका सेना वर्णादनुदात्तात् तोपधात्तो नः वर्णवाची योनुदात्तान्तस्तोपधस्तदन्तादनुपसर्जनात् प्रातिपदिकाद्वा गीप् तकारस्य नकारादेशस्य एनी एता रोहिणी रोहिता वो तो गुणवचनात् उदन्तात् गुणवाचिनो वा गी स्यात् मृद्वी मृदुः बह्वादिभ्यश्च एभ्यो वा गी स्यात् बह्वी बहुः कृतिकारादक्तिनः रात्रि रात्रिः सर्वतोक्तिनर्थादित्येके शकटी शकटी पुंयोगादाख्यायाम् योपुमाख्या पुंयोगात् स्त्रियां वर्तते ततो गीस् गोपस् स्त्री गोपी पालकान्तान्न प्रत्ययस्थात्कात् पूर्वस्यात् इदाप्यसुपः प्रत्ययस्थात्कात् पूर्वस्याकारस्येकारः स्यादापि स आप्सुपः परो न चेत् गोपालिका अश्वपालिका सर्विका कारिका अतः किं नौका प्रत्ययस्थात् किं शक्नोतीति सका असुपः किं बहुपरिव्राजका नगरी सूर्याद्देवतायां चाबुवाच्यः सूर्यस्य देवता स्त्री सूर्या देवतायां किं सूर्यागस्त्ययोश्छे च ज्ञान च यलोपः सूरी कुंती मानुषीयम् इंद्र वरुण भव सर्व रुद्र मृड हिमारण्य यव यवन मातुलाचार्याणामानुक् एषामानुगागमा स्याद्गीश्च इंद्रस्य स्त्री इंद्राणी वरुणानि भवानी सर्वाणि रुद्राणि मृडानि हिमारण्ययोर्महत्वे महाधिमं हिमानि महदरण्यमरण्यानि यवाद्दोषे दृष्टो यवो यवानि यवनान् लिप्यां यवनानां लिपिर्यवनानि मातुलोपाध्याययोरानुग्वा मातुलानि मातुली उपाध्यायानि उपाध्यायी आचार्यादडत्वञ्च आचार्यस्य स्त्री आचार्याणि आर्यक्षत्रियाभ्यां वा वाच्यः अर्याणि अर्यक्षत्रियाणि क्षत्रियः क्रीतात् करणपूर्वात् क्रीतान्ताददन्तात् करणादेः स्त्रियां गीस् स्यात् वस्त्रक्रीति क्वचिन्न धनक्रीता स्वाङ्गाच्योपसर्जनात् असंयोगोपधात् असंयोगोपधम् उपसर्जनं यस्वाङ्गं तदन्ताददन्तात् गीष्वा स्यात् केशानतिक्रांता अतिकेशी अतिकेशा चंद्रमुखी चंद्रमुखा असंयोगोपधात् किं सुगुल्फा उपसर्जनात् किं शिखा न क्रोडादि बहुवचः क्रोडादेर्बहुवचश्च स्वांगान् न गीस् कल्याण क्रोडा आकृतिगडोयं सुजघना नख मुखा संज्ञायां न गीस् पूर्वपदा संज्ञायां मदः पूर्वपदस्थान निमित्तात् परस्य न सिडः स्यात् संज्ञायां न तु गकार व्यवधानेन शूर्पणखा गौरमुखा संज्ञायां किं ताम्रमुखी कन्या जाते स्त्री विषयादयोपधात् जातिवाचि यन्न च स्त्रियां नियतमयोपधं ततः स्त्रियां गीस् स्यात् तटी वृषली कठी बहुवृचि जातेः किं मुंडा अस्त्री विषयात् किं बलाका अयोपधात् किं क्षत्रिय योपध प्रतिषेधे हय गवय मुकय मनुष्य मत्स्यानाम प्रतिषेधः हयि गवै मुकै हलस्तद्धितस्येति यलोपः मनुषी मत्स्यस्य ज्ञान यलोपः मत्सी इतो मनुष्य जातेः गीष दाक्षी उंगुतः उंगा उदंतादयोपधान मनुष्य जातिवाचिनः स्त्रिया मूंग स्यात् कुरुः अयोपधात् किं अध्वर्युर्ब्राह्मणी पंगोश्च पंगुः स्वसुरस्योकाराकार लोपश्च श्वश्रुः ऊरुत्तरपदादौपम्य उपमानवाचि पूर्वपदम् ऊरुत्तरपदं यत्प्रातिपदिकं तस्मादुंसात् करभोरुः संहितसफलक्षण वामादेश्च अनौपम्यार्थं सूत्रं संहितोरुः सफोरुः वामोरुः सार्ंगरवाद्ययो गीन सार्ंगरवादेरयो योकारस्तदन्ताच्च जातिवाचिनो गीन स्यात् सार्ंगरवि वैदी ब्राह्मणी नृनरयो वृद्धिश्च नारी यूनस्तिः युमै शब्दात् स्त्रियां तिः प्रत्ययः स्यात् युवतिः इति स्त्री प्रत्ययाः शास्त्रान्तरे
शास्त्रांतरे प्रविष्टानां बालानां चोपकारिका कृता वरदराजेन लघुसिद्धान्तकौमुदी इति श्री वरदराजकृता लघुसिद्धान्तकौमुदी समाप्ता। आज के कंठस्थ पाठ में कोई भी त्रुटि हो तो कृपया करके कमेंट बॉक्स में कमेंट करें। राधे राधे।